नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम्। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। यस्य विश्वसितं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थं महेश्वरम्। स्पष्टम्? सद्गुरूणां रामकृष्णाचार्याणाम् अनुग्रहेण प्रचाल्यमानायां व्याख्यानमालायां तिष्ठान् विश्वस्य नत्वा अद्यतनं पाठमारभे। चिन्तनम्। तत्र अस्माभिः वेदमन्त्राणां प्रामाण्यविषयकः विचारः क्रियमाणः अस्ति। तत्र पूर्वपक्षसूत्राणि तु यः आलोचितानि तदनु सिद्धान्तसूत्रं वयं पश्यन्तः स्मः। तत्रापि विशिष्य अविशिष्टस्तु वाक्यार्थः गुणार्थेन पुनश्रुतिः परिसंख्या अर्थवादो वा मन्त्राणां फलम् इति सूत्राणि दृष्टानि। तदनु मन्त्राभिधानात् इति सूत्रमपि परिशीलितम्। अविरुद्धं परमिति च तस्मिन् क्रमे अविधाने अर्थवादः इति सूत्रं अस्माभिः इदानीं वक्तव्यमस्ति। इदं सूत्रं तस्याः आपत्तेः वारकमिति चेत् अविद्यमानवचनात् दोषः आपादितः अस्ति। वेदार्थानाम् अर्थः नास्ति, वेदानाम् अर्थो नास्ति, यतः अविद्यमानः अर्थः अत्र प्रस्तूयते। यथा चत्वारि शृङ्गा त्रयोऽस्य पादा द्वे शीर्षे सप्तहस्तासोऽस्य वृथा बद्धो वृषभोरोर्विधि महोदेवो मर्त्या आविवेश इत्यनेन मन्त्रेण प्रतिपाद्यमानः अर्थः नैव विद्यते। यस्य वृषभस्य चत्वारि शृङ्गाणि स्युः त्रयो वा पादाः शीर्षद्वयं न भवितुमर्हति इत्यतः अविद्यमानस्य अर्थस्य प्रतिपादनात् मन्त्राणाम् अनर्थक्यम् इति पूर्वपक्षसूत्रमासीत्। तत्र समाधानार्थम् इदं सूत्रमारुतम् अभिधाने अर्थवादः।
असतः अर्थस्य अभिधायके वाक्ये गौणस्य अर्थस्य उक्तिः द्रष्टव्या। यत्र अर्थः न भवितुमर्हति इति तत्र मुख्यार्थः न ग्राह्यः, गौणार्थः ग्राह्यः। तद्यथा चत्वारिशृङ्गात्रयोऽस्य पादाः इत्यनेन साक्षात् वृषभो नोच्यते, यज्ञः उच्यते, कथं तत्र अन्वयः विशेषणसम्भवः इति चेत् चत्वारि शृङ्गानि, अस्य यज्ञस्य शृङ्गानि चत्वारि सन्ति। तानि कानि? होता, अध्वर्युः, उद्गाता, ब्रह्मा इति शृङ्गवद् प्रधानभूताः वक्षस्थानं वहन्ति। चत्वारो गणाः, तेषां चतुर्णां गणानाम् अध्यक्षाः। होतृगणः, उद्गातृगणः, ब्रह्मगणः, अध्वर्युगणः। अतः एते चत्वारः शृङ्गस्थानापन्नाः, ते उच्यन्ते चत्वारि शृङ्गा इत्यनेन। त्रयोऽस्य पादाः इत्युक्तम्। के पादाः? प्रातः सवनादयस्त्रयः पादाः। यज्ञे सौत्यमः यस्मिन् दिने अभिषमणं भवति तस्मिन् त्रीणि सवनानि भवन्ति। प्रातः सवनं, माध्यन्दिनं सवनं, तृतीयसवनम्। इदं यत् सवनत्रयं तदेव पादस्वरूपमस्ति यज्ञस्य। अतः त्रयोऽस्य पादाः इत्यनेन प्रातःसवनादयस्त्रयः पादाः। द्वे शीर्षे, ते के? पत्नी यजमानौ द्वे शीर्षे। पत्नी यजमानः अनयोः शिरस्त्वात् शिरोवत् प्राधान्यं। पत्नी यजमानो यज्ञस्य शीर्षे। सप्तहस्तासोऽस्य, सप्तहस्तासः ते के? गायत्री आदीनि सप्त छन्दांसि हस्ताः। गायत्री, उष्णिक, अनुष्टुप, बृहती, पंक्ति, तस्तुप, जगति इति यानि छन्दांसि सप्त वर्तन्ते तानि हस्तस्थानापन्नानि वर्तन्ते। यतोहि एभिश्छन्दोभिरेव स्तोत्रं, शस्त्रम् इत्यादिकं कर्तव्यं भवति इति हेतोः हस्तस्थानापन्नम्। द्वे शीर्षे सप्तः त्रिधा बद्धः। त्रेधा बद्धः अस्ति। कथं बद्धः? ऋग्वेदादिभिः त्रिभिः वेदैः त्रेधा बन्धनम्। होत्रकाः सर्वे ऋग्वेदाध्यायिनः स्युः, सूक्तान् मन्त्रान् पठन्ति इत्यतः ऋग्वेदेन बद्धः। होतृगणस्य तावत् ऋग्वेदस्य प्राधान्यम्। होत्रकाः ऋग्वेदिनः स्युः, यतोहि ते ऋग्वेदे पठिताः मन्त्राः एव तत्र पठनीयाः भवन्ति इति हेतोः। अध्वर्युगणः यजुर्वेदिनः सर्वे यजुर्वेदिनः स्युः। तत्र आध्वरप्रयोगे ये मन्त्राः सन्ति तेषां प्रायेण यजुष्वात् राजदृगपि वक्तव्या इति तु उक्तमेव अस्ति। प्रायेण यजुर्वेदगताः मन्त्राः तत्र भवन्ति। एवम् उद्गातगणः सामवेदेन भवति। उद्गातगणे ऋत्विजः ते सर्वे सामवेदिनः भवन्ति इति हेतोः सामभिः स्तुवन्ति। अतः उद्गातगणे सामवेदिनः भवन्ति। सवनाख्यपादत्रयविशिष्टः एवमेव पत्नी यजमानौ इति द्वे शीर्षे तस्य यज्ञस्य।
गायत्र्यादीनि सप्तछन्दांसि हस्तत्वमापन्नानि ऋग्वेदादिभिः ऋषिर्वेदैः अयं यज्ञः बद्धः तादृशः कामप्रदः महो देवः मर्त्यान् आविवेश तादृशः यज्ञाख्यः महान् देवः मर्त्यान् आविवेश अस्मान् प्राप्नोतु स्वयं प्रौढः यज्ञरूपः देवः मर्त्यान् आविवेश इति मनुष्याः एव अत्र अधिकारिणः तादृशः यज्ञः अस्मत्सम्बन्धी भवतु इति प्रार्थना क्रियते अतः चतुशृङ्गविशिष्टः वृषभो नास्ति इति मन्त्रमादाय आनत्सख्यं वक्तव्यं भोः ईदृशः अर्थः ग्राह्यः इत्युच्यते लोकेऽपि एवं गौणप्रयोगाः दृश्यन्ते यथा चक्रवाकस्थली हंसदन्तावली काशवस्त्रा शैवलकेशिनी इत्येवं नद्याः श्रूयमाणत्वात् नाम नद्योः नाम क्रियते चक्रवाकस्थली हंसदन्तावली किं नदीनां दन्तादिकं भवति किं न भवति तथापि गौणत्वात् तथा प्रयोगः इति यथा एवं वृषभः इत्यनेन यज्ञः उच्यते तदुक्तानि विशेषणानि एवं संयोजनीयानि इति वदति एवम् ओषधेत्रायस्व श्रोतग्रावाणः इत्याद्यसेदन सम्बोधनानि स्तुतिपरत्वेन योजनीयानि अविद्यमानवचनात् अचेतने अर्थबन्धनात् इति तदनन्तरं हेतुः उक्तः तद् अत्रैव सङ्गृह्णाति अचेतने अर्थबन्धनमपि न दोषाय यत्र अचेतनोऽपि उपकारी भवति औषधेत्रायस्व शमोदग्रामः इत्याद्यचेतनसम्बोधनानि स्तुतिपरत्वेन यस्मिन् वपने ओषधिरपि त्रायते तत्र वपनकर्ता त्रायते इति किमु वक्तव्यम् ओषधिरपि त्रायते चेत् तर्हि वपनकर्ता तु त्रायते सावधानेन मनसा छेदादिकम् अकृत्वा कुर्यात् इति शृणोदग्रावाणः इत्यत्र ग्रावाणोऽपि प्रादुर्वाकं शृण्वन्ति किन्तु विद्वांसः ब्राह्मणाः इति आमन्त्रणाभिप्रायः अतः अविद्यमानवचनात् अचेतने अर्थबन्धनात् इत्यत्र अविद्यमानवचनत्वं नास्ति अचेतने अर्थबन्धनं तावत् स्तुतिपरतया योजनीयम् ओषधिरपि त्रायते इत्यतः तत्र औषध्यभिमुखीकरणं न विवक्षितम् तद्वारा अपनकर्तुः अभिमुखीकरणमेव उच्यते लक्ष्यते इति अग्रे विरुद्धार्थप्रतिपादनादित्युक्तम् अर्थविप्रतिषेधात् अदितिर्द्योदतिरन्तरिक्षम् अदितिर्माता सविता सपुत्रः इत्यत्र एकस्याः एव अदितेः बहुरूपत्वम् उच्यते तद् विरुद्धम् इति तत् समाधानं वदति गुणात् अविप्रतिषेधः स्यात् यथा त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देवदेव इति प्रयोगे सर्वस्यापि युष्मद्रूपत्वम् अङ्गीक्रियते त्वमेव माता त्वमेव पिता इति तथा अत्रापि भणम् इति गौणप्रयोगात् एवम् एकरुद्रदेवत्ये कर्मणि एकः रुद्रः शतरुद्रदेवत्ये शतं रुद्राः इति विरोधः नाम साक्षात् शरीररूपत्वेन
अयमेव माता अयमेव पिता इति चेत् विरोधः गौणार्थस्वीकारे नाथा यथा मयि प्रिया तद्वदयं मयि प्रियः इत्यतः अन्यथा या प्रीतिः मत्प्रियणात्वं मत्पालने अर्थे मातुतुल्यः अस्ति इति हेतोः मातुसादृश्यात् मातृत्वं तत्र आरोप्य त्वमेव माता इति प्रयोगः सः न विरुध्यते एवमेव अदितेः अपि स्वतः तद्रूपत्वे विरोधः स्यात् किन्तु तत् साम्यात् तत्र प्रयोगः तन्न विरुध्यते एवम् एकरुद्रदेवस्य क्रमणि एकः रुद्रः इति अतः अविरुद्धार्थत्वम् अर्थविप्रतिषेधोऽपि नास्ति मुख्यार्थप्रतिपादने सति विरोधः स्यात् गौणार्थस्वीकारे विरोधो न भवति गुणादविप्रतिषेधः इत्यनेन परिहतं भवति इत्युक्त्वा स्वाध्यायवद् अवचनात् अग्रे अग्रिमः हेतुरुक्तः यथा कश्चित् छात्रः पठन् अस्ति अवगातमन्त्रं पठन् अस्ति पूर्णिका नाम योषित् तत्र अवगातं कुर्वती अस्ति तत्र अवघातसमकालं मन्त्रपठनेपि अर्थज्ञानं न भवति यथा स्वाध्यायकाले अर्थबोधकत्वं मन्त्राणां नास्ति एवं प्रयोगस्थानमपि इत्युक्तं तस्य समाधिरुच्यते विद्यावचनम् असंयोगात् वेदविद्याग्रहणकाले अर्थस्य यदवचनं तद् अयज्ञसंयोगात् उपपद्यते पठनकाले सः अर्थं न जानाति इत्यतः सः मन्त्रः अर्थं न बोधयति अर्थबोधकत्वं मन्त्राणां नास्ति सम्यक् अस्ति इत्युच्यते तद् युज्यते किमर्थं तदानीं पठ्यमानस्य मन्त्रस्य यज्ञसंयोगः नास्ति यज्ञसंयोग अभावेन अनर्थकोऽपि मन्त्रः तत्र पठितुं शक्यते वेदविद्याग्रहणकाले अर्थस्य यद् अवचनं तत् अयज्ञसंयोगात् असंयोगः नाम यज्ञसंयोगाभावः अयज्ञसंयोगात् बोध्यते न हि पूर्णिकायाः अवघातः यज्ञसंयोगः नापि मानवकः यज्ञमन्तष्ठते अतः यज्ञ अनुपकारात् तत्र अर्थविवक्षा तत्र अर्थविवक्षा यज्ञोपकारकत्वं तत्र मन्त्रस्य नास्ति इति हेतोः तत्र मन्त्रस्य विवक्षा अर्थविवक्षा न क्रियते यदा तु यज्ञे पठ्यते मन्त्रः अतः यज्ञ अनुपकाराः तत्र विवक्षा अतः यज्ञे तु यदा पठ्यते तदानीं तु अर्थेन सहैव पठनीयम् अर्थज्ञः अध्वर्युश्च अर्थज्ञः एवं होता च अर्थज्ञः एव भवति चेदः तयोस्तावत् अर्थबोधः जायते एव इत्युक्तम् अतः स्वाध्यायवदवचनात् इति या आपत्तिः युक्ता तस्याः अपि समाधानं दत्तं तदग्रे अविज्ञेया इत्युक्तम् अर्थज्ञाने योग्यता अस्ति चेत् अर्थज्ञानं भवति किन्तु योग्यतावतामपि नाम बुद्धिमतामपि विद्यमानस्यैव अर्थस्य ज्ञानं भवति यत्र तु अर्थः एव नास्ति तस्य ज्ञानं नैव भूत्वर्हति यथा शरण्येव जर्भि इत्यादीनां मन्त्राणाम् अर्थः एव नास्ति सम्यक् सात इत्यादीनां तत्र मन्त्राणाम् अनर्थक्यं भवति इति आपादनं पूर्वसूत्रम् तस्य समाधानम् उच्यते सतः परम् अविज्ञानम्
भवता ज्ञानं न जायते इत्यतः तत्र अर्थो नास्ति इति उच्यते। नाम प्रत्यक्षे विषयस्य कारणत्वमिव विषयाभावे प्रत्यक्षं न जायते इति उच्यते। घटविषयकप्रत्यक्षार्थं चक्षुसन्निकर्षः आलोकसंयोगः इति यथा कारणसामग्री अपेक्षया तत्र विषयोऽपि प्रविशति। यतोहि सर्वासु सामग्रीषु सत्स्वपि यदि घटः नास्ति चेत् घटप्रत्यक्षं न जायते। एवं पूर्वपक्षी एवं मन्यते अत्र अन्या सर्वापि सामग्री अस्ति, उच्चारयितुः होतुः श्रोतुश्च अध्वर्योः अर्थज्ञानयोग्यता अस्ति, तथापि अर्थः न जायते। किं कारणम्? अर्थस्य अभावात्, तस्य मन्त्रस्य अर्थाभावात् अर्थज्ञानं न जायते इति आपादितम्। तथा न वक्तव्यं भवतु। सर्वस्यापि कदाचित् संशयः इति भवेत्। संशयः नैव भवति चेत् नास्ति। तादृशसंशयनिवारणार्थम् उपायस्तावत् ग्रन्थान्वेषणम्, विषयदर्शनं कर्तव्यम्। तथा ग्रन्थान्तरदर्शनं यः करोति तस्य तेन तु अर्थः अवगम्यते। भवता न अवगम्यते चेतावता तत्र अर्थो नास्ति इति न वक्तव्यम्। सतः परम् अविज्ञानं, सतः अर्थस्य परम् अविज्ञानं, ज्ञानाभावः। ज्ञानं न जायते चेतः अर्थ एव नास्ति इति न आपादितव्यम्। विद्यमानः एव अर्थः त्वया नावगम्यते। विद्यमान एव अर्थः प्रमादात् आलस्यादिभिः न विज्ञायते। तेषां निगमनिरुक्तव्याकरणवशेन धातुतः अर्थः परिकल्पयितव्यः। येषां मन्त्राणाम् अर्थः न ज्ञायते स्पष्टतया घटकपदानाम् अर्थज्ञान अभावात्, तत्रापि उपायस्तावत् निरुक्ताध्ययनं भवति। निरुक्तस्य विचारः यः अस्ति सः उपायः भवति, निरुक्तपाठः इति। यदि पठ्यते चेत् तत्र अर्थः अवगम्यते, अन्यथा नास्ति। तेषां निगमनिरुक्तव्याकरणवशेन धातुतः अर्थः परिकल्पितव्यः। यथा ऋण्ये एव जर्भरी तुर्फरी तो नैतोषेव तुर्फरी परफरीका उदन्यजे वजेव नाम देरु तामे जरायु वज्रम मरायु। अनेन का देवता स्तूयते इति न ज्ञायते। पदानि च केवलं महाप्राणवन्ति तावदेव, किन्तु अर्थपुष्टिः तत्र नास्ति इति आशङ्कायाम् उच्यते। अश्विनोः अभिधानानि तानि जर्भरी तुर्फरीतु इत्येवमादि, न्येव जर्भरी तुर्फरीतु इत्यादीनि अश्विनोः अभिधानानि। कथं ज्ञायते? अश्विनी देवतयोः अश्विनोः द्वित्वं युगलदेवते, अत्रापि द्विवचनं दृश्यते। तेषु हि द्विवचनान्तत्वं लक्ष्यते। द्विवचनान्तत्वमात्रेण आश्विनत्वं सिद्ध्यति वा इति चेत् सिद्ध्यति। कथम्? आश्विनं चेतुं सूक्तम् अश्विनोः काममप्राह इति दर्शनात्। नाम अस्य सूत्रस्य अन्ते अन्तिमे वाक्ये सिद्ध्यामस्त्वं स नियामवाजमानो मुद्रं सरथेहोपायातं यशोनपक्वं मधुगोष्वन्तरा भूतांशो अश्विनोः काममप्राह इति अश्विनोः लिङ्गं तत्र दृश्यते। तस्मात् लिङ्गात् ततः प्राक्तनैः द्विवचनान्तैः शब्दैः अश्विनोरेव स्तुतिः क्रियते।
आश्विनजयं कृतम् अश्विनो कामपुराः इति दर्शनम्। एतदेव अभिप्रेत्य निरुक्तकारो व्याचष्टे जर्भरी भर्तारौ इत्यर्थः, तृफरी तु हन्तारौ इत्यर्थः। जर्भरी इत्यस्य द्वै धातोः हरिप्रत्ययः कृतद्वित्वस्य जर्भरी इति रूपं योजनान्तम्। तृफरीतु इत्यस्य तृफधातोः हरीतु प्रत्ययः, अतः तृफरीतु इति रूपम् इति। एवम् अम्यक्सा इत्यादावपि उन्नेयम्। नाम यत्र यत्र आनन्दसख्यम् आपादितम् अम्यक्सादेन्द्रस्य इति अर्थः नास्ति इत्यापादितम्, तत्र शृण्येव इत्यस्य मन्त्रविषये किञ्चित् विवरणं दत्तम्। एवं रीत्या अम्यक्सादे इत्यत्रापि अम्यक् इति समीपे इत्यर्थः, अंशुधातोः निष्पन्नम् अम्यक् इति रूपम् इति उन्नेयं निरुक्तग्रन्थाध्ययनेन युक्तः अर्थः चेतव्यः तत्र, न तु आनर्थक्यम् आपादनीयम्। अनित्यसंयोगान् मन्त्रार्थक्यम् इति अग्रे उक्तम्। अविज्ञेयात् अनित्यसंयोगात्, नाम नित्यसंयोगात् नाम किन्ते कुर्वन्ति कीकाटेषु का भुवनाशिरं दुह्रे नतापन्ति घर्मम् आनो भर प्रमागन्दस्य वेदो नीचा शाखं न घवन्तन्दयानः इत्यत्र अनित्येन अर्थेन सह संयोगः अस्ति। अतः अनित्येन अर्थेन संयोगात् मित्राणाम् आनर्थक्यं, यथा प्रमगन्धः नाम राजा उच्यते, नीचा शाखं नाम जनपदः उच्यते। तर्हि प्रमगन्धाख्य राज्ञः प्राक् अयं मन्त्रः न स्यात्। अतः अनित्येन अर्थेन सह मन्त्राणां संयोगः अस्ति इति हेतोः मन्त्राणाम् अनर्थक्यम् इति आपादितम्। उक्तश्च अनित्यसंयोगः, अनित्यसंयोगः उक्तः, तद्विषये परिहारः उक्तः। कथं परिहारः इति चेत् प्रथमपादस्य अन्तिमाधिकरणे स्वयम् अनित्यसंयोगदोषः उक्तः, परिहृतः। तथा हि तत्र पूर्वपक्षे वेदानां पौरुषेयत्वं वक्तुं काठकं कालापकम् इत्यादि पुरुषसम्बन्धाविधानं हेतुकृत्य अनित्यदर्शनाच्च इति दोषान्तरं सूत्रितं, हेत्वन्तरं सूत्रितम्। तस्य हेतोः समाधानं बवरः प्रावाहणिरकामयेत। बवरः प्रावाहणिरकामयेत इत्यनित्यानां बबरादीनाम् अर्थानां दर्शनात् ततः पूर्वमसत्वात् पौरुषेयत्वं वेदः, पौरुषेयो वेदः इति आक्षेपः कृतः। तस्य आक्षेपस्य समाधानं एवं कृतं, परन्तु श्रुतिसामान्यमात्रम्। तस्य एव अर्थः, यत् नाम तत्र बबरशब्देन कश्चित् पुरुषः विवक्षितः इति नोच्यते, बबरशब्देन वायुर्विवक्षितः, न तु तत्र अनित्यः बबराख्यः कश्चित् पुरुषः विवक्षितः, किन्तु बबर इति शब्दानुकृतिः। तथा सति बबर इति शब्दं कुर्वन् वायुरभिधीयते। एवं प्रावाहणिः इति कश्चित् पुरुषः इति नोच्यते,
प्रकर्षेण वहनशीलः प्रावाहणिः। अतः अस्य राज्ञः प्राक् अयं मन्त्रः नासीत्। तदनन्तरं केनचित् दत्त्वा अत्र स्थापितं निबद्धमिति मन्त्राणां पौरुषेयत्वशङ्का अनित्यसंयोगः इत्यादिकं नास्ति। तेन देवतैव उच्यते सामान्यत्वात्। तच्छब्दसामान्यमात्रं विशेषः नाम कश्चित् पुरुषः एव उक्षितः इति विशेषे व्यवस्थापनं न क्रियते। बब्बरशब्देन यो यः अर्थः अस्ति तत् तेषु अन्यतमः ग्राह्यः। तत्र बब्बर इति शब्दम् अनुकुर्वन् वायुरेव अत्र उच्यते बब्बरशब्देन। एवं प्रावाहणिशब्देन प्रकर्षेण वहनशीलः वायुरेव उच्यते। तदेवं कस्यचिदपि दोषस्य असम्भवात् विवक्षितार्थाः मन्त्राः स्वार्थप्रकाशनायैव प्रयोक्तव्याः। एवं रीत्या मन्त्राणाम् आनर्थक्यबोधनार्थम् आनर्थक्यदोषापादनार्थं यो यः हेतुः स्वीकृतः यद्यद् आपादनं कृतं सर्वस्यापि परिहारः कृतः इति हेतोः अर्थप्रकाशनार्थत्वे सति कस्यचिदपि दोषस्य असम्भवात् विवक्षितार्थाः मन्त्राः स्वार्थप्रकाशनायैव प्रयोक्तव्याः। अनेन एवकारेण अदृष्टवारणं स्यात्। इति शङ्कायां ननु अर्थप्रकाशनत्वे सति दृष्टं प्रयोजनं लभ्यते इति युक्तिमात्रमिदमुच्यते। न त्वेतदुपोद्गतं किञ्चित् श्रौतं लिङ्गं पश्यामः इत्यादित्य उत्तरं सूत्रयति। भवता सर्वत्रापि काचित् युक्तिः प्रदर्श्यते, किन्तु अर्थ वेदानाम् अर्थवत्वमस्ति इत्यत्र किञ्चित् श्रौतं प्रमाणमस्ति किम् इत्या लभ्यते इति आशङ्का। अर्थप्रकाशनत्वेऽस्ति दृष्टप्रयोजनलाभः नाम किम् आनर्थक्यं यः आपादयति तत् एवं वाञ्छति अदृष्टार्थः मन्त्राः इति। अदृष्टप्रयोजनार्थं मन्त्राः पठ्यन्ते इति। भवान् दृष्टं प्रयोजनं कल्पयितुं शक्नोमि, दृष्टं प्रयोजनम् अर्थबोधः इति। अतः दृष्टप्रयोजनसमन्वयात् दृष्टप्रयोजनसाधनार्थम् अर्थप्रकाशनार्थत्वम् अङ्गीक्रियते। तत्र अर्थप्रकाशनार्थं काश्चन युक्तयः सर्वत्र उच्यन्ते। किन्तु अर्थप्रकाशकत्वं मन्त्राणाम् अस्ति इत्यत्र श्रौतं प्रमाणं किञ्चित् अस्ति वा इत्याशङ्कायाः उत्तरं पठयति। लिङ्गोपदेशश्च तदर्थवत्। लिङ्गोपदेशः यः अस्ति सः तत् मन्त्राणाम् अर्थवत्त्वं भवति। मन्त्राणाम् अर्थवत्त्वे अङ्गीकृते एव लिङ्गोपदेशः अर्थवत् भवति, प्रयोजनवत् भवति। यथा आग्नेय्या आग्नेय्ध्रम् उपतिष्ठेत इति श्रूयते। आग्नेय्या आग्नेय्ध्रम् उपतिष्ठेत इति तस्य अयमर्थः अग्निः देवता यस्याः ऋचः सा इयम् आग्नेयी। तया अग्निदेवताकया ऋचा आग्नेय्ध्रम् आग्नेय्ध्रस्थानम् उपतिष्ठेत इति। अत्र हि उपस्थानम् उपदिशति ब्राह्मणं नाम उपस्थानस्य उपदेशं बोधयति। उपस्थानं कर्तव्यम् इति कर्तव्यत्वेन उपस्थानं बोधयति इदं ब्राह्मणं। तद् ब्राह्मणं प्रतीकं न गृह्णाति, किन्तु आग्नेयी इति शब्दं वदति। अत्र हि उपस्थानम् उपदिशत् ब्राह्मणम् अग्नेय इत्यनया उपतिष्ठेत इति मन्त्रप्रतीकं पठित्वा नोपदिशति, किन्तु आग्नेयीत्वलिङ्गेन उपदिशति। तेन किं जातम्? यदा मन्त्राणाम् अर्थः अस्ति तत्र तेन अर्थेन यदा अग्निः स्तूयते तदानीमेव तस्य देवतात्वं भवति। देवतात्वादेव अयं मन्त्रः इयं ऋक् आग्नेयी भवति। यदा तस्यां ऋचि अग्निः प्राधान्येन प्रतिपाद्यते
तदा तस्याः ऋचः अग्निर्देवता भवति। यदा अग्निर्देवता भवति तदानीं यमृत आग्नेयी भवति। तथा सति आग्नेयी इति देवतावाचि तद्गान्तरनिर्देशः उपपद्यते। यदि मन्त्राणाम् अर्थः एव नास्ति इति पक्षे प्रतिपाद्यमानत्वम् अग्नेः न भवति। अग्नेः प्रतिपाद्यमानत्व अभावात् अग्निर्देवता अस्य मन्त्रस्य तद्धितः नोपपद्यते। तद्धितस्य अनुपपत्तौ आग्नेयी शब्दोऽपि नोपपद्यते। यदि मन्त्राणाम् अर्थवत्व अभावे अग्नेय इत्यनेन उपतिष्ठेत इत्येव वक्तव्यं, न तु आग्नेय्य इति वक्तव्यं। किन्तु आग्नेय्या अग्निध्रोपतिष्ठते इति ब्राह्मणमस्ति। अतः श्रुतौ आनुकूल्यमस्ति वा श्रुतिसम्मतिरस्ति वा इति भवता पृष्टं तत्र इदमेव भूतिमर्हति। तथा सति आग्नेय्या इति देवतावाचि तद्गान्तरनिर्देशः उपपद्यते। यदा तस्यां ऋचि अग्निः प्राधान्येन प्रतिपाद्यते तदा तस्याः ऋचः अग्निर्देवता भवति। अर्थवत्त्वे अङ्गीकृते तत्रापि प्राधान्येन प्रतिपादने, विशेषणतया प्रतिपादने तु देवता न भवति। प्राधान्येन प्रतिपाद्यते तदा तस्याः ऋचः अग्निः देवता भवति। तथा सति आग्नेय्या इति देवतावाचि तद्गान्तरनिर्देशः उपपद्यते। अर्थबोधकत्वे अङ्गीकृते तथा सति विशिष्य अग्नेः प्राधान्येन स्तुतिः मन्त्रेण क्रियते चेत् तस्मात् अयम् उपदेशः तन्मन्त्रवाक्यम् अर्थवदिति बोधयति। आग्नेय्य आग्नेयमुपदिश्येत इति यः उपदेशः सः तादृशमन्त्ररूपं वाक्यं तदर्थवत् इति बोधयति। अतः विवक्षितार्थत्वात् अर्थप्रत्यायनार्थं प्रयोगकाले मन्त्रोच्चारणम् तस्मिन्नेव विवक्षितार्थत्वे लिङ्गान्तरं सूत्रयति। ऊहः ऊहः प्रकृतौ आम्नातस्य मन्त्रस्य विकृतौ समवेतार्थत्वाय तदुपजितपदान्तरस्य प्रक्षेपेण पाठः ऊहः। प्रकृति यागे प्रकृतित्वेन उपदिष्टमित्कर्म तत्र यः मन्त्रः पठितः तस्य विकृतौ समवेतत्वाय विकृतौ पुनः पाठः न कर्तव्यः एतावद् वैलक्षण्यमित्यर्थम्। विकृति यागे तत्र या देवता तदुचित पदान्तरस्य प्रक्षेपेण पाठः ऊहः। तद्यथा अन्वेनं माता मन्युताम् अनुपितानुभ्राता पशुबन्ध प्रयोगे उपाकरणात् प्राक् नाम देवतायाः प्रार्थना क्रियते अस्याः पशोः प्रत्येकम् अङ्गं तत्तद् देवतायै गच्छतु अस्य पशोः हिंसा मा भूत् दैव्याश्रमिदान आरभुद्धम् उत मनुष्या उपनयतमिध्यादुर आशासाना मेधवतिभ्यां मेधम् इति तत्र अधिकुप्रैषः इत्युच्यते। तत्र विद्यमानः ब्राह्मणभागः अयम् अन्वेनं माता मन्युताम् अनुपितानुभ्राता सगर्भ्यो न सखा सहा इति। तत्र यदा एकः पशुः भवति तत्र अन्वेनं माता मन्युताम् इति। पशुद्वित्वे अन्वेनौ माता मन्युताम् बहुत्वे च अन्वेनान् माता मन्युताम् इति ऊहः कर्तव्यः। एतन् मन्त्रव्याख्यानरूपं ब्राह्मणम् एवम् आमन्यते। न माता वर्धते न पिता। वर्धते इत्यस्य शब्दवृद्धिः एकवचनात् द्विवचनं तावत् वृद्धिः इत्युच्यते। तत्र मातृशब्दस्य वा पितृशब्दस्य वा शब्दवृद्धिः न भवति। येन शब्दस्य इदं शब्दस्य वृद्धिर्भवति। तत्रेदं चिन्तनीयं किमत्र शरीरवृद्धिः निषिध्यते आहोस्वित् शब्दवृद्धिः। न माता न वर्धते न पिता इत्येतत्। एकवचनान्तस्य मातृशब्दस्य मातरौ इति द्विवचनान्तत्वेन
द्विवचनान्तत्वेन वा मातरः इति बहुवचनान्तत्वेन वा प्रयोगः शब्दवृद्धिः इत्युच्यते। तत्र न तावत् शरीरवृद्धिः निषेद्धुं शक्यते। शरीरवृद्धिः न माता न वर्धते इति शरीरवृद्धेः निषेधः मन्त्रेण उच्यते इति वक्तुं न शक्यते। वस्तुतः जायमानायाः वृद्धेः शब्देन विरोधेऽस्ति किं निषेधेऽस्ति किं भविष्यति? तत् प्रतिबन्धः वाक्येन कर्तुं शक्यते वा? न शक्यते। अतः शरीरवृद्धिनिषेधः नास्ति तत्र। न तावत् वृद्धिः निषेधुं शक्यते। बाल्य कौमार यौवनादि वयोनुसारेण तद्वृद्धेः प्रत्यक्षत्वात्। अतः शब्दवृद्धिनिषेधः एव परिशिष्यते। एकवचनान्तस्य द्विवचनान्ततया विरोधः इति शब्दवृद्धिः अत्र न भवति इत्युच्यते। मातृशब्दात् मातृशब्दपितृशब्दयोः विशेषाकारेण वृद्धिनिषेधात् इतरस्य एनम् इति शब्दस्य अर्थानुसारिणी वृद्धिः सूचिता भवति। एतावता किम् आगतमिति चेत् यदि मन्त्राणाम् अर्थोत्पन्नं नास्ति चेत् तेन शब्दस्य अर्थापेक्षतया वृद्धिः कथम् उपपादिता स्यात्? प्रत्यर्थे खलु विरोधः वृद्धिः, किन्तु अर्थबोधकत्वं नाङ्गीक्रियते इति पक्षे अत्र वृद्धिः नैव प्राप्नोति। तद्निषेधात् इतरस्य एनम् इति शब्दस्य अर्थानुसारिणी वृद्धिः सूचिता भवति। तत्र यदि अर्थः न विवक्ष्येत तदा पशुद्वित्वे द्विवचनं पशुबहुत्वे बहुवचनं च कथम् ऊह्येत? तस्मात् विवक्षितार्थाः मन्त्राः तस्मिन्नेव अर्थे लिङ्गान्तरं सूत्रयति विधिशब्दाच्च। मन्त्रव्याख्यानरूपः ब्राह्मणगतः शब्दः विधिशब्दः इत्युच्यते। मन्त्रव्याख्यानरूपः यः ब्राह्मणगतः शब्दः सः विधिशब्दः इत्युच्यते। तथैव माम्नायते शतं धीमा शतं वर्षाणि जीव्यास्मेत्येव ददाह इति शतपथब्राह्मणे। शतं धीमाः इति मन्त्रस्य शब्दस्य व्याख्यानं नैव क्रियते। शतं धीमाः शतं वर्षाणि जीव्यास्म। तत्र शतं हिमाः इत्येतद् व्याख्येय मन्त्रस्य प्रतीकम्। अवशिष्टं तु तस्य तात्पर्यव्याख्यानम्। मन्त्रस्य अविवक्षितार्थत्वे किं नाम तात्पर्यं मन्त्रे व्याख्याय। मन्त्रे अर्थे सत्येव खलु तत् तात्पर्यविषयीभूतं न वा इति तत्र तात्पर्यविषयीभूतार्थप्रतिपादनाय व्याख्यानम् इत्यादेः अपेक्षा भवति। यदा मन्त्राणाम् अर्थः एव नास्ति चेत् तर्हि तत्र किं तात्पर्यविषयीभूतं व्याख्यानम् इत्यादिकं भवितुमर्हति। अतः मन्त्राणाम् अनर्थके तावत् तदर्थं तात्पर्यबोधनार्थं यद् ब्राह्मणं प्रोक्तं तस्यापि वैयर्थ्यमेवस्य। तस्मात् विवक्षितार्थाः मन्त्राः प्रयोगकाले स्वार्थप्रकाशनाय उच्चरितव्याः। अत्र सङ्ग्रहश्लोकौ मन्त्रा उदु प्रशस्तेति किमदृष्टैकहेतवः यागे पूतपुरोडाश प्रसनादेश्च भासकाः। मन्त्राः ये वर्तन्ते मन्त्राणां किम् अदृष्टमात्रहेतवः वा जनकाः वा गुरुप्रशस्ते इत्यादयः यागे अपूतपुरोडाश प्रसनादेश्च भासकाः। पुरोडाशप्रसनादभासकाः ये मन्त्राः ये किम् अदृष्टे अदृष्टायैव प्रयुज्यन्ते वा उत अन्यदपि किञ्चित् फलमस्ति इति आशङ्का। ब्राह्मणेनापि तद्भानात् मन्त्राः पुण्यैकहेतवः न तद्भानस्य दृष्टत्वात् दृष्टं वरमदृष्टतः। ब्राह्मणेनापि तद्भानात् यतोहि सः अर्थः ब्राह्मणेनापि उच्यते इत्यतः अतः मन्त्राणां पुण्यमेव फलम् अदृष्टमेव फलम् इत्याशङ्कायां न तद्भानस्य दृष्टत्वात् दृष्टं वरम् अदृष्टतः। पुण्यैकहेतवः इति न
तद्भानस्य दृष्टत्वात् मन्त्रात् अर्थबोधः भवति शाब्दबोधे लोके यथा शब्दात् अर्थबोधः एवं वैदिकेभ्यः अपि शब्देभ्यः अर्थबोधः भवत्येव तद्भानस्य अर्थबोधस्य दृष्टत्वात् अदृष्टतः दृष्टं वरम् अदृष्टार्थकल्पनापेक्षया दृष्टे सत्यदृष्टकल्पनायाः अन्यायत्वात् इति न्यायेन अदृष्टार्थत्वं न वक्तव्यं किन्तु दृष्टार्थम् अर्थप्रत्ययनार्थमेव मन्त्राः पठ्यन्ते इति वक्तव्यम् इति मन्त्रानर्थक्यपरविचारः अत्र समाप्तिमेति। तर्हि येन हेतुना ब्राह्मणेन उच्यते इति हेतोः मन्त्राणाम् अर्थोत्तमं नास्ति इति विचारः आरब्धः। तर्हि मन्त्राणाम् अर्थोत्तमं तु साधितं। तर्हि उक्तरीत्या मन्त्राणाम् अर्थोत्तमं भवतु नाम तर्हि ब्राह्मणानाम् अर्थोत्तमं मास्तु। मन्त्रब्राह्मणयोर्वेदनामधेयम् इति वेदस्य लक्षणं क्रियते इत्युक्तं। तत्र एकदेशस्य मन्त्रस्य अर्थबोधकत्वम् अस्ति न वा इति शङ्कितं। तत्र पुनः सिद्धान्तसूत्राणि पठितानि। अतो हेतोः मन्त्रभागस्य अर्थोत्तमम् अस्ति इति आगतम्। अस्तु तर्हि तस्यैव अर्थोत्तमस्तु ब्राह्मणानाम् अर्थोत्तमं मास्तु इति विचारः अग्रे भविष्यति। नन्वस्तु मन्त्रभागस्य प्रामाण्यं ब्राह्मणभागस्य न तद्विद्यते इति विचारः। तं विचारं वयं श्वः सायङ्काले यस्य निःश्वसितं वेदाः योगेदे निर्ममे तमहं वन्दे विद्यातीर्थम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।